नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरा प्रमथनाथमहेश्वराय मन्दारमुख्य तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनारविन्दा सूर्याय दक्षाध्वरनाशनाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमाधि मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय सुदिव्यदेहाय दिगम्बराय तस्मै अकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पटेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रि आयुधं एकबिल्वं शिवार्पणं त्रिशाकैर्बिल्वपत्रैश्चा ह्यच्चिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रैश्च पूजिते नन्दिकेश्वरे शुद्ध्यन्ति सर्वपापेभ्यः एकबिल्वं शिवार्पणं सालिग्रामशिलामेकाञ्जातुभिप्राययोऽर्पयेत् सोमयागमहापुण्यम् एकबिल्वं शिवार्पणं दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं एक बिल्वं शिवार्पणम् लक्ष्म्याः स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एक बिल्वं शिवार्पणं दर्शनं बिल्वृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मद्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एक बिल्ं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते ॐ शिव ॐ शिव परात् ॐ शिव ॐ शिव परात्पर शिव ओङ्कार शिव तव चरणम् ओङ्कार शिव तव चरणम् नमामि शङ्कर भजामि शङ्कर नमामि शङ्कर भजामि शङ्कर उमा महेश्वर तव चरणम् उमामहेश्वर तव चरणम्